श्रीमन्नारायणीयं दशकं 24 हिरण्याक्षेपोत्रि प्रवरवपुषा देव भवता हतेशोकक्रोधक्लपितधृतिरेतस्य सहजः हिरण्यप्रारम्भः कशिपुरमरारातिसदसि प्रतिज्ञामातेने तव किल वधार्थं मधुरिपो विधातारं घोरं सखलु तपसि त्वानचिरतः पुरः साक्षात्कुर्वन् सुरनर मृगाद्यैरनिधनम् वरम् लब्ध्वा दृप्तो जगदिह भवन्नायकमिदम् परिक्षुन्दन्निन्द्रादहरत दिवम् त्वामगणयन् निहन्तुम् त्वाम् भूयस्तव पदमवाप्तस्य चरिपोः बहिर्दृष्टेरन्तर्दधिथ हृदये सूक्ष्मवपुषा नदन्नुच्चैस्तत्राप्यखिलभुवनान्ते च मृगयन् भियायातम् मत्वा सखलुजितकाशीनिववृते ततोऽस्य प्रह्लादस्तमजनिसुतो गर्भवसतौ मुनेर्वीणापाणे रधिगतभवद्भक्तिमहिमा सवैजात्या दैत्यशिशुरपि समेत्य त्वयि रतिम् गतस्त्वद्भक्तानाम् वरदपरमोदाहरणताम् सुरारीणाम् हास्यम् तव चरणदास्यम् निजसुते सदृष्ट्वा दुष्टात्मा गुरुभिरशिशिक्षच्चिरममुम् गुरुप्रोक्तम् चासाविदमिदमभद्राय दृढमित्यपाकुर्वन् सर्वम् तव चरणभक्त्यैव ववृधे अधीतेषु श्रेष्ठम् किमिति परिपृष्टेऽथ तनये भवद्भक्तिम् वर्यामभिगदति पर्याकुलधृतिः गुरुभ्यो रोषित्वा सहजमतिरस्येत्यभिविदन् वधोपायानस्मिन् व्यतनुत भवत्पादशरणे सशूलैराविद्धः सुबहुमधितो दिग्गजगणैः महासर्पैर्दष्टो प्यनशनगराहारविधुतः गिरीन्द्रावक्षिप्तो प्यहः परमात्मन्नै विभो त्वयिन्यस्तात्मत्वात् किमपि न निपीडामभजत ततः शङ्काविष्टः स पुनरतिदुष्टोऽस्य जनको गुरूक्त्या तद्गेः किल वरुणपाशैस्तमरुणत् गुरोश्चासान्निध्ये सपुनरनुगान् दैत्यतनयान् भवद्भक्तेस्तत्त्वम् परममपि विज्ञानमशिषत् पिता शृण्वन्बालप्रकरमखिलम् त्वत्स्तुतिपरम् वृषान्धप्राहैनम् कुलहतक कस्ते बलमिति बलम् मे वैकुण्ठस्तव च जगताम् चापि सबलम् स एव त्रैलोक्यम् सकलमिति धीरो यमगदीत् अरे क्वासौ क्वासौ सकल जगदात्मा हरिरिति प्रभिन्ते स्म स्तम्भम् चलितकरवालो दितिसुतः अतः पश्चाद्विष्णो न हि वदितुमीशोऽस्मि सहसा कृपात्मन् विश्वात्मन् पवनपुरवासिम् मृडय माम्।